I have this vakya. संस्कृत भारतीयं श्लोकमस्ति खलु एनाक्षर समाम्नाय अभिगम्य महेश्वरात् कृष्णं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनि सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीय प्रवेशाय लघुसिद्धान्तकौमुदीं तावदेव. I don't have that shloka. I'll send it. I'll send it in this class, and you can chant the same thing. Okay. Astu, Next astu. class. Actually, I was thinking to send it. But anyway, अत्र आरम्भं करोतु. इदानीम् अत्र वक्रतु महाकाय. पेज नंबर 11 अस्ति खलु. भ्रातुः शृणु इति अस्ति खलु. तद् आरभ्य पठतु. भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मनः धर्मार्थोपहितं वाक्यमिह चामुत्र च क्षमम्. अत्र पदविभागः अपि पठतु. पदविभागः भ्रातुः शृणु समादेशं सुग्रीवस्य महात्मानः धर्मार्थोपहितं वाक्यम् इह च अमुत्र च क्षमम्. तात्पर्यं पठामि. पठतु. कोऽपि नास्ति खलु. भवत्याः क्रमः एव. किमर्थं समयेन आगच्छन्ति सर्वे? जानामि महोदय. टुडे मार्निंग also we didn't have class. हेमा महोदय अमेरिका गतवती खलु. गतवती. एतत् वर्गः तु एप्रिल् मासपर्यन्तम् एव खलु. अनन्तरं विरामकालः. अनन्तरं नूतनवर्गः खलु. नूतनवर्गः. अस्तु, एप्रिल् मासपर्यन्तमेव. अस्तु, पठतु. तात्पर्यं Please listen to the message of the noble brother Sugriva. Meritorious and beneficial words will bring good here on this earth and there in the other world. Anvaya Rachana. Shunu is listen. Kaha. Tvam is karta. Tvam shunu. Kim shunu. Samadesham is a karma. Kasya samadesham. Sugrivasya samadesham. कीदृशस्य सुग्रीवस्य महात्मानः पुनः कीदृशस्य भ्रातुः अस्ति. अस्ति is understood, I think. अस्ति verb. किम् अस्ति? वाक्यम् अस्ति. वाक्यं कर्ता अस्ति. कीदृशं वाक्यं? धर्मार्थोपहितं. कथम अस्ति? क्षमम् अस्ति. कुत्र क्षमम्? इह इत्र क्षमम्. पुनः कुत्र? अमुत्र च. विशेषः. Even this stanza contains two sentences. Samadesham shunu and first one. Second one is vakyam asti. Second point. In the absence of a verb, a shloka consisting of words in nominative case should be supplied with either asti or bhavati. The process is called adhyahara. Adhyahara janati va kim asti iti? Like asti and bhavati, we have to assume it's not there. Yeah, it's not there, and we have to include it. Asti and va ika anantara bhavati. एतत् अध्याहारः इति वक्तव्यम्. अत्र किमपि नास्ति चेत् we have to include. अत्र शृणु मध्यमपुरुषे एकवचनं खलु. किमर्थम् अत्र शृणु मध्यमपुरुषे एकवचनं? शृणु लोट् लकार अस्ति. त्वं शृणु. त्वम् इति अस्ति. अतः तत्र
शृणु इति मध्यमपुरुषे एकवचनं समावेशं समादेशम् आदेशमत्र सम्यक्तया आदेशमत्र अत्र एतदेव कर्मपदमत्र अस्ति अनन्तरं कस्य समादेशं कः उक्तवान् एतत् सुग्रीवस्य समादेशं षष्ठी एकवचनं खलु महात्मनः सुग्रीवः तु महात्मनः अनन्तरम् अत्र भ्रातुः अपि षष्ठी विभक्ति न षष्टिः नास्ति अत्र प्रथमा विभक्ति प्रथमा विभक्ति एकवचनमेव भ्रातुः प्रथमा विभक्ति एकवचनम् अनन्तरम् अत्र किम् अस्ति अत्र वाक्यमेव धर्मार्थ उपहितम् अत्र धर्म अर्थ उपहितं three things धर्म अर्थ उपहितं हितम् इत्युक्ते अत्र किमपि अत्र सूचितमेव हितं सर्वदा सम्यक् भवति एव अन्येषां कृते सम्यक् भवति एव कुवार्ता नास्ति सुवार्ता एव सम्यक्तया वार्ता भवति एतत् करणीयम् एतत् न करणीयम् इति अत्र उपहितम् अनन्तरं क्षमम् इह अमुत्र इदानीम् अत्र अग्रे पठतु adverb is the answer one gets when the question katham is raised on the verb patati katham patati shigram patati mandam patati katham asti kshamam asti means is capable of. If in a stanza in the absence of the subject tvam the verb is second person madhyam purusha is however expressed, then the word tvam should be supplied. Patasi. Kaha patasi tvam. Patasi is Patasi? Patasi is madhyama purusha ekavachana. Okay. So, in the light of the above special and previous general points, the present shloka can be construed in the following way. Bratuhu mahatmanaha sugrivasya samadesham tvam shrunu dharmartopahitam vakyam iha amutra cha kshamam asti. What is the meaning of amutra, Mahoday? Amutra atra kim asti atra? I think other outside the world or atra on this earth and in the other world. Iha means asmin stale nasti. Must be just outside in the other world. अमुत्र नास्ति इत्युक्ते अत्र इह नास्ति एव इह नास्ति एव अत्र जन्मान्तरम् इति अस्ति खलु अस्मिन् जन्मनि नास्ति इति अस्तु अग्रे please this is Anvayartha. Please listen to the message of the noble brother Sugriva. Meritorious and beneficial words will bring good here on the earth and there in the other world. Amutra. Rules for prose order. Prose order is Anvayakrama. Following are the rules to be followed while giving the prose order of a verse. Following these, try to give the prose order and meaning of Sanskrit verses. 1. Words in the stanza must be carefully split up. That is Pada Vibhaga, Pada Padachera. Then second, nouns, verbs, and indeclinables must be identified. Third, nouns in the same case must be put together. Fourth, kaha, ka, kim, and such other questions must be put with regard to the verb. 5. The question kidrishaha
with reference to the nouns elicits the adjectives. 6. The question kim krutva, after doing what, with reference to the verb, elicits the indeclinables ending in tva. 7. If there are more... studied all these things, no? Bhavati किञ्चित् पठितवती अनन्तरम् अत्र तस्याः नाम चित्रा अपि पठितवती खलु अत्र एतत् प्रश्नमस्ति एतत् कथं भवति कः भवति का किम् अनन्तरं कुत्र भवति कस्मात् एतत् भवति अस्ति इति भवति अस्ति अत्र नास्ति अस्ति भवति इति अध्याहाररूपेण अत्र अस्ति कर्मपदं किम् अनन्तरं कर्ता किम् अनन्तरं कथम् एतत् भवति एतत् सर्वे अत्र पठितवन्तः इदानीम् अत्र केन सह कया सह एतत् सर्वं तत्र दत्तं खलु कर्तृपदं किम् अत्र एक्साम्पल् पठतु example 14 when a verse has this one both a common noun and a name referring to 14 page number 14 page 14 okay sorry page 14 example the question kena saha and kesha saha elicit an kaya saha kalu kaya saha elicit an answer which refers to the person accompanying the kartru. Example, Ramaha Lakshmanena saha gacchati. Ramaha Sitaya saha gacchati. Here the question to be asked are Ramaha Kena saha gacchati and answer is Ramaha Lakshmanena saha gacchati. So, Ramaha Kaya saha gacchati, Ramaha Sitaya saha gacchati. Kaya iti strilinga padam kalu. Kaya strilinga. Kena iti kaha. पुल्लिंग पदस्य तृतीया विभक्ति एकवचनं केन यत्र यत्र तृतीया विभक्ति आगच्छति अत्र सः इति पदमपि आगच्छति सः पूर्वपदम् इति अस्ति अत्र भवत्याः समीपे समासपुस्तकम् अस्ति वा 30 रुपीस् मध्ये एतत् संस्कृतभारत्यां नास्ति वा समासपुस्तकम् अत्र एतत् दत्तं किम् अस्ति चेत् अत्र सः पूर्वपद पुत्रेण सह तदेव अत्र भवति केन सह लक्ष्मणेन सह इति अस्ति अनन्तरं the question kena elicits the subject kartravachaka and instrument karanavachaka. Ramaha banena ravanam hatavan. Ramaha kena hatavan banena hatav is the karana. So kena बाणमिति इन्स्ट्रुमेण्ट् अस्ति खलु इन्स्ट्रुमेण्ट् अत्र यत्र यत्र इन्स्ट्रुमेण्ट् आगच्छति तत् समये तृतीया विभक्ति एव बाणेन कर्तृकरणे कृता बहुलम् इति सूत्रेण कर्तृकरणे कृता बहुलम् इति सूत्रेण अत्र तृतीया विभक्ति भवति अनन्तरम् अग्रे रामेण रावणः निहतः रावणः केन निहतः रामेण कर्ता so that is कर्मणि प्रयोगः is अत्र निहतः नि उपसर्गपूर्वकः प्रत्ययः पदपरिचय एतदेव रामेण 311 यत्र भवति तत्र कर्मणि भवति 311 रामेण रावणः हतः निहतः इति अस्ति अत्र कर्मणि रामेण इति कर्ता भवति when verbs like to send and to take along are used, there will be two words in the accusative case. One of them answer the question kim, while the other kutra. That is Dvitiya Vibhakti. Gopaha ajam gramam nayati. Gopaha, go. Cowherd takes the sheep to village. Gopaha kam nayati, ajam nayati. And Gopaha kutra nayati, gramam nayati. So both are answers to
द्वितीया विभक्ति किं कुत्र खलु हा किं कुत्र नयति ग्रामं नयति and काम नयति अजाम नयति अजाम इत्युक्ते पदं गोट न स्त्रीलिङ्गपदं खलु अतः एव काम इति कम् इति नास्ति काम okay if it is pullinga it will be kam okay when prose order is given for yukma shloka, a feature where verses have a common verb, the common verb is to be picked out and the prose order given together. A yukma shloka means for where verses have a common verb. Completely verb will be common only. Okay. Completely. Okay. So one complete slokam is there, 4-line slokam. And only one verb. Only one verb. Common verb for everything. And sometimes in Bhagavad Gita, verb will not be in first slokam. Correct. And the verb will be in second slokam. So we have to identify. Okay. When the indeclinable krute is used, the question kimartam is to be put. So krute is avyayam. So kimartam we have to put. Idam pustakam balakanam krute asti. This book is meant for the boys. Kimartam or we can say kimartam asti or we can say kesham krute asti. Balanam krute asti. बालकानां कृते अस्ति अत्र कृते इत्युक्ते मोस्ट्लि पञ्चमी वन्लि बालकानाम् अत्र इदं पुस्तकं बालकानां कृते अस्ति अत्र केषां कृते अपि वक्तुं शक्यते एव किमर्थं केषां कृते बालकानां कृते तावदेव इतः पर्यन्तं किमपि सन्देहः भवति वा प्रश्नः उदेति वा बालकानां इस् which षष्ठी बहुवचनं खलु षष्ठी ओके षष्ठी बहुवचनं बालकानां कृते the indeclinables and the vocatives which doesn't suit the objectives should be set aside while giving prose order. Okay, that means avyaya and sambodhana vibhakti. Tat deva mam raksha. Therefore, O God, protect me. In this sentence, the word tat does not suit to any other word. Deva is sambodhana vocative case. These should be set aside. That means when we write the Anvaya Krama, we will not use this the avyayam here. When the words bhavan and bhavati are used in a verse and there is no verb, the verb asti or bhavati must be supplied. Though bhavan refers to the second person, the verb will not be on the second person because of the rule bhavat yogena madhyamaha. Bhavat yogena madhyamaha. Bhavat. Bhavan. समीपे अस्ति तिष्ठति एव भवान् कुत्र वसति इत्येव वयं भवसि इति न भवति त्वं कुत्र भवसि इति न भवति अत्र भवत्योगे न मध्यमः भवत्योगे न मध्यमः भवत् इति किं पदं भवत् इति प्रातिपदिकं खलु प्रथमपुरुषे एकवचनमेव भवान् भवति इति स्त्रीलिङ्गपदं भवान् इति पुल्लिङ्गपदम् अत्र भवान् refers to the second person. The verb will not be on second person. It's not bhavati yoge na madhyamah. अतः भवान् एव. Okay. Only if we say tvam, it will be madhyama purusha. If you say bhavan, it will be prathama purusha. Yes. The question kim kartum? Kartum with the verb elicits a dative infinitive as an answer. Indeclinables ending with tumun. There is tumun pratyaya is there. It's an avyayam. Saha patitum vidyalayam gacchati.
सः किं कर्तुं विद्यालयं गच्छति पठितुम् इस् आन्सर् तुमुनान्तम् अस्ति चेत् किं कर्तुं पृष्टव्यम् then vyanjana sandeha next one shall I read this or okay so pravesha lessons dealt with sandhi in vowels. Let us know about sandhis in consonants. When a consonant is followed by either a consonant or a vowel, the change that takes place is known as vyanjana sandhi. Chutva sandhi, shtutva sandhi, and jashtva sandhi and anunasika sandhi are 4 important types of vyanjana sandhi. Example: manas plus shantihi, manas shantihi. Kas plus chit, kaschit. Sarit plus chalati, sarit chalati. भवती जानाति वा कथं भवति इति? मनस् इति अस्ति, शान्तिः इति भवति. अत्र शान्ति दृष्ट्वा अत्र सकारस्य स्थाने शकारः भवति. स्तोः चुनाचुः इत्यनेन चुत्वसन्धि स्तोः चुनाचुः. अनन्तरम् अत्र तदेव भवति, सकारस्य स्थाने शकारः कश्चित् इति भवति. तत्रापि स्तोः चुनाचुः इत्यनेन चुत्वसन्धि भूत्वा सरीत् इति अस्ति. अत्र चकारः परवर्ण अस्ति, अनन्तरं तकारः पूर्वम् अस्ति. अत्र चकारः दृष्ट्वा तत्र अपि स्तोः चुनाचुः इत्यनेन तकारस्य स्थाने चकारः अत्र चरित् चलति इति भवति. सरित् चलति सर्वत्र एतदेव. When sakara and the letters of tavarga are either followed by or preceded shakara and the letters of chavarga, sakara is replaced by shakara and tavarga is replaced by chavarga. This is known as chutva sandhi. इदानीं वयं दृष्टवन्तः एतदेव खलु. संग्राह्य विषयाः. A description of the boundary of our country in the Puranas. Uttaram yat samudrasya himadreschaiva dakshinam varsham tat bharatam nama bharati yatra santatihi. The land that is to the north of the ocean and to the south of the Himalayan mountain is known as Bharatavarsha. The people of the land are called Bharatiya. So yat samudrasya uttaram himadreschaiva dakshinam varsham tat bharatam nama bharati yatra santatihi. अत्र किमपि नूतनतया नास्ति एव. नास्ति. अस्माकं द सिटिजन् आफ् इण्डिया इस् काल्ड् एस् सन्ततिः. भारती यत्र सन्ततिः तत् भारतीय इति वक्तुं शक्नुमः. What is santatiः? सन्ततिः सिटिजन् खलु. भारतीय सिटिजन् भारती अस्ति. अस्माकं भारतदेशे यः वसति सः सन्ततिः एव, भारतीय सन्ततिः. सिटिजन् आफ् India, citizen of India. Okay. अत्र शिक्षा प्रथमपाठः बालकः एव पतितवान् सिंहः अदावत् तुलसीदासः. अत्र किं भवति पठतु. Complete the following sentence with suitable participles. बालकः एव पतितवान्. I don't know what I should do. Complete. बालकः एव पतितवान्. अत्र पूर्वम् एतत् दृष्टवन्तः इति. अत्र किमपि एतत् विषये नास्ति एव. अग्रे पठतु. सिंहः अधावत् तुलसीदासः आनन्दितवान् योद्धः रोदनं कृतवान्.
उत्तरं कुत्र भवति? अग्रे भवति खलु? अग्रे उत्तरं नास्ति महोदय. They have not given any answers. So for these, I don't know what is the answer for the first. अत्र बालकः एव पतितवान्. अत्र तवतु खलु पतितवान्. तवतु अदावत् अत्र लङ् प्रत्ययम्. अनन्तरम् आनन्दितवान् एतदपि तवतु. रोदनं कृतवान् एतदपि तवतु. अग्रे पठतु. Write the prose order of the following verse. नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयम् उदीरयेत्. So udirayet means must read and jayam is Mahabharata. उदीरयेत् इति अस्ति. उत् इति उपसर्गपूर्वकः ईरयेत् इत्युक्ते वदति इति अस्ति. नारायणं नमस्कृत्य लबन्तं नमस्कृत्य नरं चैव च एव अत्र वृद्धिसन्धिः. नरोत्तमं नरः उत्तमं नरोत्तमम् अकार उकार मेलनेन अत्र गुणसन्धिः. देवीं द्वितीयविभक्ति एकवचनं. सरस्वतीम् अपि व्यासम् अपि ततः गुणसन्धिः भूत्वा विसर्गस्य स्थाने उत्वं भूत्वा ततः जयं जयम् अत्र उदीरयेत्. अत्र किमपि नास्ति, वर्णमेलनमेव. So udirayet is that vidhiling, is it? Udirayet. Okay. And prose order? Prose order अत्र किमपि नास्ति, समीचीनमेव अत्र. That's what. अत्र नारायणं नमस्कृत्य नरं चैव नरोत्तमम्. अत्र नारायणं नमस्कृत्य नरं च एव नरोत्तमम्. देवीं सरस्वतीं व्यासं ततः जयम् उदीरयेत्. तेषां कृते अत्र जयमेव भवति इति. Any other? Any other questions? No, I think it's okay. That's what, only prose order is the same. That's all, no? Agre gacchemo. Agre is second, Shiksha, second chapter, I think. Manohi hetuhu sarvesham indriyanam pravartane. Mind is the cause of all the activities of the sense organs. अत्र नारायणं नमस्कृत्य अत्र प्रथमं किं कर्तव्यं चेत् नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततः जयम् उदीरयेत्. अत्र एतदपि वक्तुं शक्यते, जयं वदतु. केषां कृते जयं वक्तव्यम्? प्रथमं नमस्कारं करोतु. केषां कृते? नारायणस्य कृते नमस्कारं करोतु. अनन्तरं सः नारायणः. अनन्तरम् अत्र सरस्वती देवीं व्यासम् एते तेषां कृते अत्र नमस्कारं करोतु. अनन्तरं जयः अपि वदतु इति. नरं नरोत्तमम् इस् नरस्य उत्तमं सः एव खलु. नरः इत्युक्ते नरः इत्युक्ते मनुष्यः एव. नरोत्तमं नराणाम् उत्तमः यः सः. सः अपि नारायणरूपेण आगतवान् खलु भूमिं.
कृष्णरूपेण आगतवान्, रामरूपेण आगतवान्। अतः सः तु आगतवान्, अतः एव अत्र नरोत्तमम् इति अस्ति। परन्तु अत्र he cannot be compared with anyone, खलु? आगतवान् मनुष्यरूपेण, अहं मानुषं मन्ये इत्यनेन एव रामः उक्तवान्। अतः एव अत्र अस्त्रमेव अत्र स्वीकृतवान्, शस्त्रं न स्वीकृतवान्, खलु? सः सर्वं जानाति एव, सङ्कल्पमात्रेण अत्र रावणं हन्तुं शक्यते एव, परन्तु अहं मानुषं मन्ये इति उक्तवान्, खलु? अतः एव अत्र कष्टम् अनुभूतवान्। ओके। व्यासः एतत् महाभारतं कृतवान्। अनन्तरम् अत्र सरस्वती वयं जानीमः, गाडेस् आफ् नालेज्। सः तु नारायणः अत्र बद्रिकाश्रमं मध्ये नरः अर्जुनः भवति, नारायणः अपि नारायणनेव भवति। सः सर्वत्र तिष्ठवान्, खलु? नारायणरूपे सः एव तिष्ठति, अनन्तरं नारायणरूपे सः एव तिष्ठति, नरनारायणः। तावदेव अत्र नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यास ततः जयम् उदीरये। से जयं केषां कृते? तेषां कृते। अत्र नारायणः अस्ति, नरनारायणः अस्ति, अनन्तरं सरस्वती अस्ति, व्यासः अस्ति। तेषां कृते जयं वदतु। बिफोर् टेलिङ्ग् जयः, तेषां कृते प्रथमं नमस्कारं करोतु इति। नमस्कृत्य वदतु इति। इतोपि सन्देहः अस्ति वा? नो महोदय, इट्स् ओके, अंडर्स्टूड। अत्र वेदव्यासः एव, खलु? अत्र पूर्वं सर्वत्र तिष्ठति एव वेदाः। सः एव अत्र आगत्य चतुर् ऋक् यजुर् साम अथर्वण इति अत्र विभागः कृतवान्, खलु? अतः तस्य कृते अत्र नमस्कारं करोतु। अनन्तरं गाडेस् आफ् सरस्वती नालेज्, अतः तेषां अत्र नमस्करोतु। अनन्तरम् अत्र नरनारायणः नररूपेण अस्ति, नारायणरूपेण अस्ति, सः एव कृष्णः, सः एव अत्र रामः। बद्रिकाश्रमं मध्ये अर्जुनरूपेण नरः इति रूपेण तिष्ठति, नारायणरूपेण सः अपि तिष्ठति। अत्र किञ्चित् वदति एव अर्जुनस्य कृते, तावदेव। व्यासः भागवतमपि कृतवान्, खलु? सत्यवती व्यासस्य माता अस्ति। जानाति खलु एतत् सर्वं? जानाति। अस्तु, महाभारतम् अस्ति, महाभारते एतत् सर्वम् अस्ति। अग्रे पठतु। अग्रे शिक्षा द्वितीयपाठः। मनो हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तने। Mind is a cause of all the activities of sense organs. So mano is मनः हि हेतुः, हेतुः अत्र कारणं, मनः हि कारणम्। अत्र मनस् सम्यक्तया अस्ति चेत् अत्र किमपि क्लेशः नास्ति। मनः सम्यक्तया नास्ति चेत् अत्र बहवः क्लेशः भवति एव। सर्वेषाम् इन्द्रियाणां प्रवर्तने, अत्र इन्द्रियः अस्ति, एतत् अत्र दमः शमः अपि अस्ति, खलु? दमः शमः बाह्य इन्द्रियाणि, अनन्तरं पुरतः यत् अस्ति एतत् सर्व मनः,
सर्वाणि बाह्य इन्द्रियाणि अपि अस्ति, अनन्तरं दमः शमः कर्तव्यमेव। एतत् समीचीनतया अस्ति चेत् तत्र किमपि क्लेशः नास्ति एव। अस्तु, अग्रे पठतु। हेतुः मीन्स् कारणं। ओके, mind is a cause. Okay, हेतुः, मनः हि हेतु. Okay, sir. प्रवर्तने is activities. वर्तते खलु, वर्तते, अस्ति, भवति, अस्ति एव। वृत्तधातुः, वृत्तधातुः वर्तते, वर्तते, अस्ति। अन्यपदम् अस्ति, अस्ति, भवति, प्रवर्तते, वर्तते, एतत् सर्वाणि समान अर्थमेव। अस्ति इति माइंड ईस् प्रवर्तने, ईस् खलु अत्र, ईस् प्रवर्तने is what? It is the वृत्त धातुः प्रवर्तते, प्रवर्तते एव इन्द्रियाणाम्। अत्र प्रवर्तने इति अत्र तृतीया विभक्त्यां दत्तम्, अत्र प्रवर्तते एव। मनः हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तते, प्रवर्तने। अत्र प्रवर्तने इति किमर्थं दत्तम् इति, प्रवर्तते एव, प्रवर्तते is the word. प्रवर्तने, प्रवर्तते एव, प्रवर्तन इति अस्ति, प्रवर्तन इति अस्ति अत्र। दट्स् अस्ति इति एव मीनिङ्ग् प्रवर्तने। Reason for all. What is the meaning they gave there? Mind is a cause of all activities of sense organs. Cause of the activities of sense organs. Indriyanam sarvesham. Pravartanam is ityukte atra taking place for all the things, that's all. Okay. Pravartanam is ityukte moving forward. मनः एव कारणम् अस्माकम् इन्द्रियाणाम् एक्टिविटीस् अस्ति खलु, इन्द्रियाणाम् एक्टिविटीस् प्रवर्तनम् इति अस्ति अत्र, ल्युडन्तम् अस्ति अत्र, ल्युडन्तं, प्रवर्तनम् इति ल्युडन्तम् अस्ति। ओके, एक्साक्ट् मीनिङ्ग् इस् मूविङ्ग् फार्वर्ड्। अवर् इन्द्रियाः activities are going on. Yes, it's not getting stopped in anywhere. It's going on, moving forward. Okay, all the time moving forward. Moving forward. Pravartanam iti asti. Atra vartin dhatu iti asti. Vartin pra upasarga purvakah vartin iti dhatu. Okay. Atra समीचीनतया द्रष्टुं शक्यते चेत् प्र उपसर्गपूर्वकः वृत्त धातुः ल्युडन्तं, ल्युट् ल्युट् मया उक्तं खलु प्रवर्तनम् इति। ल्युट् भवनं पूर्वं मया उक्तं ल्युट्। अनन्तरम् अत्र अण अपि अस्ति, नायकः, गायकः, सर्वत्र अत्र अकः अस्ति। अत्र केन सूत्रेण इत्युक्ते अत्र युवोरणाकौ मया सूचितमेव, युवोरणाकौ इति सूत्रमस्ति, युवोरणाकौ इति सूत्रमस्ति। अतः तत्र अण अक इति भवति। यत्र अण भवति तत्र भवनं, प्रवर्तनम् इति अन् इति प्रत्याहारः आगत्य कार्यं करोति। अतः एव प्रवर्तनं ल्युडन्तमेव अत्र, ल्युट्। ओके, ल्युडन्तं। प्र उपसर्गपूर्वकः वृत्त धातु ल्युट्, प्रयोगः किमस्ति, वृत्त योगः ल्युट्। अत्र अहं प्रेषयिष्यामि ग्रूप् मध्ये, अहं स्थापयामि। मया प्रेषितं ग्रूप् मध्ये। प्र उपसर्गपूर्वकः वृत्त धातुः ल्युट्।
अग्रे किम् अस्ति अग्रे अत्र? कृदन्ताः। द्वितीयपाठः कृदन्ताः। अत्र इन्द्रियाणां प्रवर्तने इत्युक्ते अत्र सप्तमी एकवचनं प्रवर्तनं प्रवर्तने। Saptami ekavachana. That means then astu is there. Understood. न इस् अस्ति खलु अत्र मनः हि हेतुः हि एव अत्र एतदेव मनः हि हेतुः एतदेव मनः हि कारणम् अस्तु मनः हि एव therefore मनः कारणं भवति अत्र मनः हि हेतुः सर्वेषाम् इन्द्रियाणां प्रवर्तनम् इति भवति प्रवर्तने activities of all the activities of sense organs. इदानीम् अत्र द्वितीयपाठः कृदन्ताः पठतु। अन्य प्रश्नः उदेति वा? नास्ति। इदानीं स्थापयामः वा? पठेम वा स्थापयामः? स्थगनं कुर्मः वा? पठन्ति इच्छति वा? I don't mind if for you if it is okay. अत्र कृदन्ताः नूतनवर्गे कुर्मः अग्रिम शुक्रवासरे। अस्तु। Thank you very much, Mahodaya. धन्यवादः. धन्यवादः. Nobody else is there and you're still too. Yeah, that's what I'm sometimes I'm looking why it's happening like that. I don't know. Yeah, I don't know. I think whether they're traveling or what, no idea. But it's very nice of you. Very nice of you to class for one student is there. Thank you very much. Thank you. धन्यवादः. धन्यवादः.